CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 900, दशमः पाठः। त्वम् आपणं गच्छ। अम्बा: राकेश, कुत्रसि? अत्र आगच्छ। राकेशः: आम् अम्ब, कथय, किं कार्यं करवाणि? अम्बा: अद्य तव तातः कार्यालयात् विलम्बेन आगमिष्यति। त्वम् आपणं गच्छ, वस्तूनि आनय। वस्तूनां नामावली अपि अत्र अस्ति। राकेशः: अस्तु, स्यूतं ददातु। वस्तूनां नामावलीम् अहं स्वीकरोमि। अम्बा: स्वीकुरु, धनम् अपि नय। राकेशः: अम्ब, इतोपि एकं वस्तु स्वीकरवाणि? अम्बा: चाकलेहम् इच्छति खलु वत्स? रिपीट। अम्बा: चाकलेहम् इच्छति खलु वत्स? जानातु, अधिकं चाकलेहखादनं स्वास्थ्याय हानिकरं भवति। राकेशः: केवलम् अद्य एव स्वीकरोमि। अम्बा: अस्तु, मार्गे यानानां गतिं पश्यतु, अनन्तरं सावधानं पारं गच्छतु। राकेशः: आम्, अहं गच्छामि। अस्मिन् पृष्ठे चित्रे माता बालकाय स्यूतकं ददाति एवञ्च अनुरोधं करोति। द्वितीये चित्रे एकः बालकः मार्गं पारं कर्तुं चेष्टति, पादभ्यां गच्छति। पृष्ठे बसयानमस्ति, कारयानमपि अस्ति। पृष्ठसङ्ख्या 1000। अस्मिन् पृष्ठे एकं चित्रमस्ति। अत्र आपणस्य वर्णनम् अस्ति। आपणे एकः आपणिकः वस्तूनि विक्रीणोति। अन्ये जनाः वस्तूनां क्रयणं कुर्वन्ति, मूल्यानि पृच्छन्ति, वस्तूनि पश्यन्ति, किं किं क्रेतव्यं, किं किं न। आलुकमस्ति, पलाण्डुः सन्ति, शर्करा अस्ति, घृतमस्ति इत्यादीनि बहूनि वस्तूनि सन्ति। राकेशः: महोदय, कृपया एतां नामावलीं पश्यतु, वस्तूनि च ददातु। आपणिकः: पश्यामि। मुद्गः अर्ध किलोमितः, गुडः 1 किलोमितः, सर्षपः पादकिलोमितः, शर्करा 1 किलोमिता, द्विदलं 1 किलोमितं। सर्वं सिद्धमस्ति, स्यूतं ददातु, तत्र स्थापयामि। राकेशः: अस्तु, कति रूप्यकाणि यच्छानि? आपणिकः: 460 460 च रूप्यकाणि ददातु। राकेशः: महोदय, नीलवर्णा लेखनी अस्ति किम्? आपणिकः: आम्, अस्ति। राकेशः: एकं चाकलेहम्, एकां लेखनीं च ददातु, तस्य मूल्यमपि योजयतु। आपणिकः: अस्तु, लेखन्याः 20 रूप्यकाणि, चाकलेहस्य 10 रूप्यकाणि च योजयामि। आहत्य 90,400 490 रूप्यकाणि ददातु। राकेशः: आम्, 500 500 रूप्यकाणि सन्ति, स्वीकरोतु, अवशिष्टं च ददातु। आपणिकः: सर्वं स्यूते स्थापितमस्ति, 10 रूप्यकाणि अवशिष्टानि स्वीकरोतु। राकेशः: अस्तु, धन्यवादः। आपणिकः: पुनरपि आगच्छतु। पृष्ठसङ्ख्या 1100। पठन्तु, अवगच्छन्तु। अस्मिन् पृष्ठे चित्राणि सन्ति। प्रथमे चित्रे एका महिला अस्ति, एकः पुरुषः तस्य समक्षमस्ति। भवान् पिबतु। द्वितीये चित्रे एकः शिक्षकः अस्ति, समक्षं बहवः छात्राः सन्ति। यूयम् उत्तिष्ठत। तृतीये चित्रे भोजनासन्दिका वर्तते। अत्र जनाः तिष्ठन्ति, भोजनं च कुर्वन्ति।
भवन्तः खादन्तु। अपरे चित्रे एकः शिक्षकः कक्षायां पाठयति, छात्राः च सन्ति। एका बालिका उत्थाय पृच्छति, अहं संशयं पृच्छामि। अपरे चित्रे एकः बालकः पठति, शिक्षकः तं निर्दिशति, त्वं पठ। अपरे चित्रे केचन बालकाः सन्ति, ते क्रीडन्ति। वयं गच्छाम। वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। स्यूतं, प्रसेवं, थैला, बैग, रिक्तस्थानं। नामावली, नामसूचिः, सूची, लिस्ट, रिक्तस्थानम्। आपणं, वस्तुविक्रयकेन्द्रं, दुकान को, शॉप, रिक्तस्थानम्। आनय, आहर, लाओ, ब्रिंग, रिक्तस्थानम्। रिक्तस्थानम् आत्मना पूरणीयम्। पृष्ठसङ्ख्या 1200। तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। नय, गृहाण, ले जाओ, यू, टेक अवे, रिक्तस्थानम्। चाकलेह, चाकलेहः, चॉकलेट, चॉकलेट, रिक्तस्थानम्। यानानां, वाहनानां, गाड़ियों की, ऑफ व्हीकल्स, रिक्तस्थानम्। गतिं, गमनं, चलना, मूवमेंट, रिक्तस्थानम्। मुद्गः, धान्यविशेषः, मूंग, ग्रीन ग्राम, रिक्तस्थानम्। शर्करा, सिता, चीनी, सुगर, रिक्तस्थानम्। गुडः, इक्षुसारः, गुड़, जैगरी, रिक्तस्थानम्। द्विदलं, द्विदलं, दाल, पल्सेस, रिक्तस्थानम्। सर्षपः, सर्षपः, सरसों, मस्टर्ड सीड्स, रिक्तस्थानम्। अवशिष्टं, शेषभागः, बाकी, रिमेनिंग, रिक्तस्थानम्। विपणिम्, आपणवीथिं, बाजार, मार्केट, रिक्तस्थानम्। रिक्तस्थानानि आत्मना पूरणीयानि। अत्र स्थूलाक्षरैः लिखितानि पदानि पश्यन्तु। एतानि क्रियापदानि लोट्लकारे आज्ञा अथवा प्रार्थना इति अर्थयोः सन्ति। लोट्लकारः भावसूचकः अर्थात् मूड् भवति। तस्य रूपाणि पश्यन्तु। पठ धातुः लोट्लकारः। तालिका एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषः पठतु, पठतां, पठन्तु। मध्यमपुरुषः पठ, पठतं, पठत। उत्तमपुरुषः पठानि, पठाव, पठाम। पृष्ठसङ्ख्या 1300। वयम् अभ्यासं कुर्मः। प्रश्नसङ्ख्या 1। पूर्वपृष्ठस्य कोष्ठके दत्तानि रूपाणि दृष्ट्वा रिक्तस्थानानि पूरयन्तु। तालिका लिखतु, लिखतां, रिक्तस्थानं, रिक्तस्थानं, लिखतं, लिखत। लिखानि, लिखाव, रिक्तस्थानं, रिक्तस्थानं, क्रीडतां, रिक्तस्थानं, रिक्तस्थानं, क्रीडतं, रिक्तस्थानं। क्रीडानि, क्रीडाव, क्रीडाम। प्रश्नसङ्ख्या 2। निम्नलिखितेषु सुभाषितेषु लोट्लकारस्य क्रियापदानि चित्वा लिखन्तु। क, काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः, सज्जनाः सन्तु निर्भयाः। रिक्तस्थानं, मेघाः उचिते समये वर्षन्तु, तेन भूमिः सस्यैः समृद्धा पूर्णा च भवतु, एषः देशः शान्तः भवतु, सर्वे सज्जनाः भयं विना जीवनं यापयन्तु। एवं परमेश्वरं प्रति प्रार्थना अस्ति। ख, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। रिक्तस्थानं, सर्वे जनाः सुखेन तिष्ठन्तु, सर्वे रोगरहिताः भवन्तु, सर्वे शुभम् एव पश्यन्तु, कस्यापि कृते दुःखस्य अनुभवः न भवतु। पृष्ठसङ्ख्या 1400।
ग इमा आपः शिवाः सन्तु शुभाः स्वच्छाश्च निर्मलाः पावनाः शीतलाः सन्तु पूताः सूर्यस्य रश्मिभिः। रिक्तस्थानं जलं सर्वेषां कृते मङ्गलमयं मालिन्यरहितं शुद्धं च भवतु। जलं पवित्रं शीतलं च भवतु। जलं सूर्यस्य प्रकाशस्य स्पर्शेन पवित्रं भवतु। घ निन्दन्तु नीतिनिपुणाः यदि वा स्तुवन्तु लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम् अद्येव वा मरणमस्तु युगान्तरे वा न्यायात् पथः प्रविचलन्ति पदं न धीराः। रिक्तस्थानं नीतिकाराः प्रशंसन्तु अथवा निन्दां कुर्वन्तु। धनस्य लाभः भवतु अथवा धनहानिः भवतु। मरणं झटिति भवतु अथवा विलम्बेन भवतु। न्यायात् मार्गः धीराः न विचलन्ति तत्रैव ते स्थिररूपेण तिष्ठन्ति। रिक्तस्थानानि आत्मना पूरणीयानि। प्रश्न संख्या 3 उदाहरणानुगुणं लोट् लकारस्य रूपाणि लिखन्तु। यथा पठति पठतु, क्रीडामि रिक्तस्थानं, हसति रिक्तस्थानं, नृत्यति रिक्तस्थानं, खादति रिक्तस्थानं, पश्यसि रिक्तस्थानं, नयसि रिक्तस्थानं, गच्छामि रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। प्रश्न संख्या 4 उदाहरणानुगुणं बहुवचनस्य रूपाणि लिखन्तु। यथा उत्तिष्ठतु, उत्तिष्ठन्तु, आगच्छतु रिक्तस्थानम्, उपविशतु रिक्तस्थानं, गच्छतु रिक्तस्थानं, खादतु रिक्तस्थानं, पठतु रिक्तस्थानं, पततु रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। पृष्ठ संख्या 1500। प्रश्न संख्या 5 विद्यालयस्य वार्षिकोत्सवे के किं किं कुर्वन्ति इति सूचनारूपेण वाक्यानि पुनः लिखन्तु। यथा दशमकक्षायाः छात्राः वेदिकाम् अलङ्कुर्वन्ति रेखाङ्कितम्। रिपीट दशमकक्षायाः छात्राः वेदिकाम् अलङ्कुर्वन्तु। अस्मिन् पृष्ठे एकं चित्रम् अस्ति। चित्रे बालिका नृत्यं करोति। क प्रधानाध्यापकः वार्षिकं विवरणं पठति इति पदं रेखाङ्कितम्। ख बालिकाः नृत्यन्ति, नृत्यन्ति इति पदं रेखाङ्कितम्। ग यूयम् आसन्दान् स्थापयथ, स्थापयथ इति पदं रेखाङ्कितम्। घ छात्रनायकः स्वागतं करोति, करोति इति रेखाङ्कितम्। ङ मम मित्रं धन्यवादं निवेदयति, निवेदयति इति रेखाङ्कितम्। च संस्कृतशिक्षिका वेदिकां सञ्चालयति, सञ्चालयति इति पदं रेखाङ्कितम्। छ कार्यक्रमानन्तरं छात्राः उत्थाय राष्ट्रगीतं गायन्ति, गायन्ति इति पदं रेखाङ्कितम्। यथा उदाहरणे अलङ्कुर्वन्ति इति रेखाङ्कितं पदमस्ति। लोट् लकारे दशमकक्षायाः छात्राः वेदिकाम् अलङ्कुर्वन्तु, रेखाङ्कितम् अलङ्कुर्वन्ति इति पदम् अलङ्कुर्वन्तु इत्यस्मिन् परिवर्तितम्। इत्थमेव सर्वाणि रेखाङ्कितपदानि लोट् लकारे परिवर्तनीयानि। प्रश्न संख्या 6 परिच्छेदे पट्टिकातः उचितैः क्रियारूपैः रिक्तस्थानानि पूरयन्तु। पट्टिका शृण्वन्तु, गच्छन्तु, लिखन्तु, पठन्तु, पृच्छन्तु, कुर्वन्तु, वदन्तु, उत्तिष्ठन्तु, उपविशन्तु, अभिवादयन्तु। यदा अध्यापकः कक्षाम् आगच्छति तदा प्रथमं सर्वे रिक्तस्थानम्, उपचारवाक्येन तं रिक्तस्थानं, यदा सः वदति तदा एव सर्वे रिक्तस्थानं, तस्य सूचनानुसारं पाठं रिक्तस्थानं, गृहपाठं रिक्तस्थानं, परस्परं वार्तालापं न रिक्तस्थानं, प्रश्नस्य उत्तरं रिक्तस्थानं, संशयं रिक्तस्थानं, तस्य उपदेशं रिक्तस्थानं, बहिः मा रिक्तस्थानं। रिक्तस्थानानि आत्मना पट्टिका प्रदत्त पदानां साहाय्येन पूरयन्तु।
प्रश्न संख्या 7। मार्गे सूचनादीपाः फलकानि च भवन्ति। तेषां चित्राणि दृष्ट्वा पट्टिकापदैः वाक्यानि रिक्तस्थानेषु लिखन्तु। पट्टिका: तिष्ठ, प्रतीक्षस्व, वामतः गच्छ, दक्षिणतः गच्छ, यानं मा स्थापय, पदयात्रिकाः, गच्छ, अग्रे विद्यालयः। प्रथमं चित्रमस्ति वामतः गमनाय चिह्नं। द्वितीयं चित्रमस्ति दक्षिणतः गमनाय चिह्नम्। अग्रे चित्रमस्ति अग्रे विद्यालयः चिह्नम्। अग्रे चित्रमस्ति पदयात्रिणः चिह्नम्। पृष्ठसङ्ख्या 16। एकं सङ्केतदीपस्य चित्रमस्ति। तत्र रक्तप्रकाशे किं भवति रिक्तस्थानं, पीतप्रकाशे किं भवति रिक्तस्थानं, हरितप्रकाशे किं भवति रिक्तस्थानम्। अपरं चिह्नमस्ति। अत्र केन्द्रे पी इति वर्णः लिखितः, परितः रक्तवर्णः गोलाकारः अस्ति, क्रॉस् अपि अस्ति। एतत् चिह्नं कस्य अस्ति रिक्तस्थानं। प्रश्नसङ्ख्या 8। उदाहरणानुसारं क्रियापदस्य लोट् लकाररूपैः वाक्यानि पूरयन्तु। यथा: छात्राः प्रातः शीघ्रम् उत्तिष्ठन्तु। कोष्ठकम् उत् धन तिष्ठ। क अम्ब अहं क्रीडार्थं रिक्तस्थानं कोष्ठकं गच्छ। ख आगच्छन्तु वयं प्रार्थनागीतं रिक्तस्थानं गाय। ग ज्वरः अस्ति। पुत्र वृष्टौ न रिक्तस्थानं कोष्ठकं क्रीड। घ लते भवति मम उपनेत्रं रिक्तस्थानं कोष्ठकम् आ धन नय। ङ आर्ये अहम् अन्तः रिक्तस्थानं प्रविश। च अहं पृच्छामि त्वम् उत्तरं रिक्तस्थानं वद। छ यूयं शीघ्रं नगरं रिक्तस्थानं कोष्ठकम् आ धन गच्छ। ज तात वयं कदा चलचित्रं रिक्तस्थानं कोष्ठकं पश्य। उदाहरणानुसारं रिक्तस्थानानि पूरणीयानि। प्रश्नसङ्ख्या 9। चिह्नानि। प्रश्नचिह्नं, विस्मयबोधचिह्नं, पूर्णविरामचिह्नम् इति कोष्ठके भावानुसारं वाक्ये योजयन्तु। उदाहरणं: राकेश विस्मयबोधचिह्नं, कुत्र असि प्रश्नचिह्नं, अत्र आगच्छ, पूर्णविरामचिह्नं। क पुत्र किं करोषि। ख कः श्लोकं वदति। ग भवान् तत्र तिष्ठतु। घ आचार्यः कदा आगच्छति। ङ अहो रमणीयः पर्वतः। उदाहरणानुसारं वाक्यानि लिखन्तु। अस्मिन् पृष्ठे एकं चित्रमस्ति। अत्र बालकः पठति, पुस्तकम् आसन्दिकायाम् अस्ति, शिक्षकः तं निर्दिशति। पृष्ठसङ्ख्या 17। योग्यताविस्तरः। गीतमस्ति। कुरु उपकारं कुरु उद्धारम्। मा कुरु दर्पं मा कुरु गर्वं मा भव मानी मा नय सर्वं मा भज दैन्यं मा भज शोकं मुदित मना भव मोदय लोकम्। तनयं पाठय तनयां पाठय शिक्षय सुगुणं दुर्गुणं वारय। कुरु उपकारं कुरु उद्धारम् अपनय भारं त्यज अपकारम्। मा वद मिथ्या मा वद व्यर्थं न चल कुमार्गी न कुरु अनर्थं। पाहि अनाथं पालय दीनं लालय जननी जनकविहीनं।
मा पिब मादकवस्तु अपेयं मा भज दुर्व्यसनं परिहेयं मा नय क्षणमपि व्यर्थं समयं कुरु सकलं निज कार्यं सभयम्। लेखकः वासुदेव द्विवेदी शास्त्री। एतद् गीतं कण्ठस्थीकुरुत समूहरूपेण गायत लोट्लकाररूपाणि च अवलोकयत। लोट्लकारस्य क्रियापदे अधोलिखितानि चिह्नानि भवन्ति। यथा तालिकायाम् उल्लिखितं तु ताम् अन्तु। एतानि पदानि लोट्लकारपदेषु अन्ते आगच्छन्ति। यथा पठतु, पठतां, पठन्तु। परियोजनाकार्यं। प्रश्नसङ्ख्या 1। पुस्तकात् लोट्लकारस्य क्रियापदानि चित्वा लिखन्तु। संख्या 2। गृहे माता भवन्तम् अथवा भवतीं किं किम् आदिशति इति लोट्लकारे पञ्चवाक्यानि लिखन्तु। 10मः पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।